अथ अष्टाविंशतिमूर्तिस्तुतिः लक्ष्मीनारायणश्रीहयमुखदधिकृद्वामनश्रीधरेषु व्यासाशाजेत्ररामावनिजनिसहितश्रीजगन्मूलरामान् वन्दे श्रीरामनिष्कामितमतिनुतसत्पञ्चसौदर्शनार्चा पञ्चार्यङ्कद्विबाणाम्बुजयुगसहितं ह्यक्षयाख्यं च पात्रम् यदनुग्रहतः सर्वदिग्जयो भवतीप्सितः नमाम्यहं दिग्विजयरामं पूर्णधियार्चितम् वन्दे मन्देतरानन्दं दशस्यन्दननन्दनम् शुभलीलजगन्मूलरामं पूर्णधियार्चितम् सीतां जनकसञ्जातां वातां शानन्दसन्नुतां गीतां वेदैर्गुणव्रातां ख्यातां वन्दे हरौ रतां वेदव्यासगुणावासश्रुतिस्तोमविकासक पञ्चरूपनमामि त्वां पूर्णप्रज्ञकरार्चितम् अर्वास्य सर्वगर्वात्मशर्वपूर्वसुपर्वभिः वन्द्यश्रीधरभो लक्ष्मीनारायण नमोऽस्तु ते पयोऽम्बुवच्चेत्तत्रापीत्युक्तं साधयितुं पयः दधि कुर्वन्तमनिशं सेवेऽहं दधिवामनम् नाञ्चनं सञ्चकाराहं पञ्चबाणेन वञ्चितः किञ्चाम्हसां सञ्चयोऽस्ति पाहि पञ्चसुदर्शन चक्राङ्कितसुकायेष्टप्रदचक्राङ्कितानि मां पञ्चसिञ्चन्तु करुणासुधासारैरचञ्चलैः दक्षिणा वर्तते यस्मिन्लक्षणान्वितवारिजे रक्षणार्थमहं सेवे दक्षिणावर्तवारिजं काम्यान्यकर्मगम्यश्रीस्वाम्यर्चार्चनसाधनं सम्यग्भक्त्या प्रणम्यालं स्तौम्यहं रम्यवारिजं हरेर्निवासस्थानत्वादर्थाक्षयकरत्वतः अक्षयाह्वयहे पात्र वन्देऽहं त्वां निरन्तरम् पुष्कलैनः पुष्करदशुष्कान्यपवनायितम् रामनिष्कमहं सेवे पुष्कराक्षाह्वयाङ्कितम् मन्तुमन्तं कन्तुवशं हन्तुं दशमुखं खरम् प्रवीणौ रामबाणौ तौ प्रणौम्यघनिकृन्तये शिष्टश्रीसत्यबोधेष्टप्रदाष्टाविंशतिस्तुतिः सत्यसन्धेन रचिता तरङ्गयतु मङ्गलम् रामाभिधं वंशपतिं श्रीमाधवमुनीडितम् उमाधवमुखाराध्यं श्रीमाधवमहं भजे अन्नदातः प्रसन्नश्रीविठ्ठलाक्षोऽभ्यसन्नुत यन्न वेत्ता खिन्न चित्तापन्नस्त्वत्पद्यतो वमाम् इति श्रीसत्यसन्धतीर्थश्रीपादविरचिता अष्टाविंशतिमूर्तिस्तुतिः।